त्रिदणम् त्रिगुणाकारम् त्रिनेत्रम् च त्रियायुधम् त्रिजन्म पापसंहारम् एकबिल्वम् शिवार्पणम् त्रिशाखैः बिल्बपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजाम् करिष्यामि एकबिल्वम् शिवार्पणम् <BS> कोटिकन्या महादानम् तिलपर्वतकोटयः కాంచనం శలదాన ఏకబీవం శివార్పణం కాశీ క్షేత్ర నివాసం చాళభైరవ దర్శనం ప్రయాగే మాధవం దృష్ట్వాం శివార్పణం ఇందువారే వ్రతం స్థివా నిరాహారో మహేశ్వరా नक्तम् भविष्यामि देवेश एकबिल्बम् शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिक कृतम् तथा तटाकादि च सन्तानम् एकबिल्बम् शिवार्पणम् अखण्ड बिल्बपत्रम् च आयुतम् शिवपूजनम् नाम सहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गम् एकबिल्बम् सिवार्पणम् साधग्रामेषु विप्राणां तटाकम् दश कूपयो यज्ञकोटिसहस्रस्य एकबिल्बं सिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतौ कोटि कन्या महादानम् एक बिल्बम् सिवार्पणम् बिल्वानाम् दर्शनम् पुण्यम् स्पर्शनम् पापनाशनम् अघोर पाप संहारम् एक అనేక ఏక వ్రతకోటేం శివార్పణం అన్నదాన సహస్రే సహస్రోపనయనం అనేక జన్మ ఏక ఏకబీవం శివార్పణం బిల్వాస్తకమిదం పుణ్యం యః पठेच्छिव सन्निधौ शिवलोकमवाप्नोति एकबिबम् शिवार्पणम्